श्री परमेश्वर प्रीत्यर्थं तदेव लग्नं सुदिनं तदेव ताराबलं चन्द्रबलं तदेव विद्याबलं दैवबलं तदेव लक्ष्मीपते ते अन्धयुगं स्मरामि शुभे दिने शोभने मुहूर्ते अद्य ब्रह्मणः द्वितीयपराब्धे श्वेतपदाः कल्पे वैवस्वतमन्वन्तरे अष्टाविंशतितमे कलियुगे प्रथमे पादे जम्बुद्वीपे भारतवर्षे भरतकण्ठे मेरोः दक्षिणे पार्श्वे शकाब्दे अस्मिन् वर्तमाने व्यावहारिके प्रभवादिरङ्गिसंवत्सराणां मध्ये क्रोधिनाम संवत्सरे उत्तरायणे वसन्तऋतौ ऋतभमासे शुक्लपक्षे चतुर्थ्यां शुभतिथौ वासरः इन्दुवासरयुक्तायां पुष्यनक्षत्रयुक्तायां शुभनक्षत्रां शुभयोगुणफलर्णे एवं गुणविशेषेण वरिष्ठायां स्यां वर्तमानायां शुभनिधौ आज्ञानक्षत्रे विष्णुरादौ जातानां श्रीजगदात्मानं सरस्वती यतीन्द्राणाम् अनुराधानक्षत्रे वृश्चिकरादौ जातस्य श्रीनरेन्द्रदामोदरदासमोदीनामधेयस्य तेषां यजमानानां क्षेम आरोग्यदासिद्ध्यर्थं लोकक्षेमार्थं कृतवर्ष्यमाणे पूजाजपहोमकर्मणः सम्पूर्णफलसिद्ध्यर्थम् अष्टादशदिनसाध्य आरम्भप्रभृति अद्य तुरीयदिनप्रयुक्तपूजाजपहोमकर्म करिष्यामः। ॐ ब्रह्मविज्ञानं प्रथमं पुरस्ताद्विनीमतस्वरितो वेन नावः देवामत्यविनोत्पुणाचित्रेण पवित्रेण मदः सूर्यस्य रश्मिभिः सिद्धिधर्मनिधानिनः वावर्तयामि कुम्भे सिन्धाहल्यं नरकर्मणि वृक्षराजसमद्भूताश्रामाय पल्लवद्भुजः पुष्पान् कुम्भे सर्पयामि सर्वदानामनत्तरे बालिकेरसमद्भूतत्वरे द्रवसंविदा श्रीयादुरिधं सर्वं भावं वीराञ्जने तदा सहेत्रादिधादिने धवादिनविनाभवः सम्भवहं चित्रमेः माहे इमं मे मरणश्रुधिहरमध्यानमृदया त्वामवस्य गालिके तत्त्वायाभिः ब्रह्मणा मन्दमानन्दनाथाः ते यजमानो हरिर्भिः हरेणमानो वर्षेण भाद्रुदशमधमानादिप्रमोढी भूद्भवत्वरुण्येषु कमलेत्ताधिपतिं श्रीवरुणं ध्यायामि वरुणमावाहयामि वरुणकीलमाधनं वरुणाजगमः सर्वाराधने साक्षेतं सहस्रदीर्घावरुणः सहस्राक्षसहस्रमादे सभामिं विश्वनो धृत्वा अद्यनिर्बद्धताङ्गुलां हिरण्यवर्णां हरिणीं भवन्दनजतस्रजां सन्धां हिरण्मयीं लक्ष्मीं जातवेदो भावाः तस्मिन् मङ्गले लक्ष्मीनारायणं ध्यायामि आवाहयामि ॐ श्रीं कृष्णाय गोविन्दाय गोपीनवल्लभाय बलाय बलमुरुषाय बलमानन्दने वरकर्ममन्त्रेन्द्रमुग्धसहस्राणि मङ्गलहं मोदे वर्णमाधर्मणे महासुरहराय धीत्रे द्वारावलीलाय सर्वेशामराय ब्रह्मणे वरञ्जोरिषे स्वाहा तस्मिन् मङ्गले सुदर्शनमहाविष्णुं ध्यायामि आवाहयामि तस्मिन् मण्डले आर्द्रानक्षत्रदेवतां रुद्रं ध्यायामि आवाहयामि तस्मिन् मण्डले अनुराधानक्षत्रदेवतां मित्रं ध्यायामि आवाहयामि सर्वाभ्यो देवताभ्यो नमः तत्त्वसिंहारणं समर्पयामि वादयोः वाद्यं समर्पयामि अभ्यं समर्पयामि आचमनीयं समर्पयामि भोर्भुवस्सुवा शुद्धोदकस्नानं समर्पयामि सारानन्दराजमनीयं समर्पयामि वस्त्रात्रयीज्ञापवीन आभरणार्थं पुष्पाणि समर्पयामि दिव्यमरिमलगन्धां धारयामि उपरिहरिद्राकुङ्कुमं समर्पयामि अक्षतां समर्पयामि पुष्पमालां समर्पयामि पुष्पैः पूजयामि ॐ वरुणाय नमः ॐ प्रदेशते नमः ॐ स्वरूपिणे नमः ॐ अपाम्बदशे नमः ॐ मकरवाहनाय नमः ॐ दीप्तराजाय नमः ॐ जनाधिपतये नमः ॐ वरुणाय नमः ॐ अच्युताय नमः ॐ अनन्ताय नमः ॐ गोविन्दाय नमः ॐ केशवाय नमः ॐ नारायणाय
ऋषिकेशाय नमः ॐ पद्मनाभाय नमः ॐ दामोदराय नमः कमलिवासनमाभ्यो देवताभ्यो नमः समस्तोपचारान् समर्पयामि स्वां प्रसन्नं विष्णुं शशिवर्णं चतुर्भुजं प्रसन्नवदनं ध्यायेत् सर्वविघ्नोपशान्तये ॐ महागणपतये नमः ॐ श्री गुरुभ्यो नमः ॐ श्री दयानन्देश्वराय नमः ॐ पार्थाय प्रतिबोधिता भगवता नारायणेन स्वयं व्यासेन ग्रथितां पुराणमुनिना मध्ये महाभारतम् अद्वैतामृतवर्षिणीं भगवतीम् अष्टादशाध्यायिनीम् अम्ब त्वामनुसन्धतामि भगवद्गीते भवद्वेषिणीम् ॐ श्री परमात्मने नमः अथ चतुर्थोऽध्यायः श्री भगवानुवाच इमं विवस्वते योगं प्रोक्तवानहमव्ययम् विवस्वान्मनवे प्राह मुनिरिक्ष्वाकवे ब्रवीत् ॐ ह्रीं ह्रीं क्लीं सरस्वरहुं स्वाहा एवं परम्परा प्राप्तम् इमं राजर्षयो विदुः सकाले नेह महता योगो नष्टः परन्तप ॐ श्रीं ह्रीं क्लीं सहस्रारहुं स्वाहा स एवायं मया तेद्य योगः प्रोक्तः पुरातनः भक्तोऽसि मे सखा चेति रहस्यं हेतुदुत्तमम् ॐ श्रीं ह्रीं क्लीं सहस्रारहुं स्वाहा अर्जुन उवाच अपरं भगवतो जन्म परं जन्म विवस्वतः कथम् एतत् विजानीयाम् त्वमादौ प्रोक्तवान् इति ॐ श्रीं ह्रीं क्लीं सहस्रारहुं स्वाहा श्रीभगवानुवाच बहूनि मे व्यतीतानि जन्मानि तव चार्जुन तान्यहं वेद सर्वाणि न त्वं वेत्त परन्तप ॐ श्रीं ह्रीं क्लीं सहस्रारहुं स्वाहा अजोऽपि सन्नव्ययात्मा भूतानामीश्वरोऽपि सन् प्रकृतिं स्वामधिष्ठाय सम्भवाम्यात्ममायया ॐ श्रीं ह्रीं क्लीं सहस्रारहुं स्वाहा यदा यदा हि धर्मस्य ग्लानिर्भवति भारत अभ्युत्थानमधर्मस्य तदात्मानं सृजाम्यहम् ॐ श्रीं ह्रीं क्लीं सहस्रारहुं स्वाहा परित्राणाय साधूनां विनाशाय च दुष्कृतां धर्म संस्थापनार्थाय सम्भवामि युगे युगे ॐ श्रीं ह्रीं क्लीं सहस्रारहुं स्वाहा जन्म कर्म च मे दिव्यम् एवं यो वेति तत्त्वतः त्यक्त्वा देहं पुनर्जन्म नैति मामेति सोऽर्जुन ॐ श्रीं ह्रीं क्लीं सहस्रारहुं स्वाहा वीतरागभयक्रोधाः मन्मया मामुपाश्रिताः बहवो ज्ञानतपसा भूता मद्भावमागताः ॐ श्रीं ह्रीं क्लीं सहस्रारहुं स्वाहा ये यथा मां प्रपद्यन्ते तांस्तथैव भजाम्यहम् मम वर्त्मानुवर्तन्ते मनुष्याः पार्थ सर्वशः ॐ श्रीं ह्रीं क्लीं सहस्रारहुं स्वाहा काङ्क्षन्तः कर्मणां सिद्धिं
यजन्त इह देवताः क्षिप्रं हि मानुषे लोके सिद्धिर्भवति कर्मजा ॐ श्रीं ह्रीं क्लीं सहस्रारहुं स्वाहा चातुर्वर्ण्यं मया सृष्टं गुणकर्म विभागशः तस्य कर्तारमपि मां विद्यकर्तारमव्ययम् ॐ श्रीं ह्रीं क्लीं सहस्रारहुं स्वाहा मां कर्माणि लिम्पन्ते न मे कर्मफले स्पृहा इति मां योऽभिजानाति कर्मभिर्न स बध्यते ॐ श्रीं ह्रीं क्लीं सहस्रारहुं स्वाहा एवं ज्ञात्वा कृतं कर्म पूर्वैरपि मुमुक्षुभिः कुरु कर्मैव तस्मात् त्वं पूर्वैः पूर्वतरं कृतम् ॐ ह्रीं ह्रीं क्लीं सहस्रारहुं स्वाहा किं कर्म किमकर्मेति कवयोऽप्यत्र मोहिताः तत्ते कर्म प्रवक्ष्यामि यज्ञात्वा मोक्ष्यसे शुभात् ॐ श्रीं ह्रीं क्लीं सहस्रारहुं स्वाहा कर्मणो ह्यपि बोद्धव्यं च विकर्मणः अकर्मणश्च बोद्धव्यं गहना कर्मणो गतिः ॐ श्रीं ह्रीं क्लीं सहस्रारहुं स्वाहा कर्मण्यकर्म यः पश्येत् अकर्मणि च कर्म यः स बुद्धिमान् मनुष्येषु स युक्तः कृत्स्नकर्म कृते ॐ श्रीं ह्रीं क्लीं सहस्रारहुं स्वाहा यस्य सर्वे समारम्भाः कामसङ्कल्पवर्धिताः ज्ञानाग्निदग्धकर्माणम् तमाहुः पण्डितं बुधाः ॐ श्रीं ह्रीं क्लीं सहस्रारहुं स्वाहा त्यक्त्वा कर्मफलासङ्गम् नित्यतृप्तो निराश्रयः कर्मण्यभिप्रवृत्तोऽपि नैव किञ्चित् करोति सः ॐ श्रीं ह्रीं क्लीं सहस्रारहुं स्वाहा निराशीर्यत चित्तात्मा त्यक्तः सर्वपरिग्रहः शारीरं केवलं कर्म कुर्वन्नाप्नोति कल्मषम् ॐ श्रीं ह्रीं क्लीं सहस्रारहुं स्वाहा यदृच्छालाभसन्तुष्टः द्वन्द्वातीतो विवत्सरः समसिद्धवसिद्धौ च कृत्वापि न बाध्यते ॐ श्रीं ह्रीं क्लीं सहस्रारहुं स्वाहा गतसङ्गस्य मुक्तस्य ज्ञानावस्थितचेतसः यज्ञायाचरतः कर्म समग्रं प्रविलीयते ॐ श्रीं ह्रीं क्लीं सहस्रारहुं स्वाहा ब्रह्मार्पणं ब्रह्महविः ब्रह्माग्नौ ब्रह्मणाहुतं ब्रह्मैव तेन गन्तव्यम् ब्रह्मकर्म समाधिना ॐ श्रीं ह्रीं क्लीं सहस्रारहुं स्वाहा दैवमेवापरे यज्ञम् योगिनः पर्युपासते ब्रह्माज्ञावपरे यज्ञम् यज्ञेनैवोपजुह्वति ॐ श्रीं ह्रीं क्लीं सहस्रारहुं स्वाहा श्रोत्रादीनीन्द्रियाण्यन्ये संयमाग्निषु जुह्वति शब्दादीन् विषयानन्ये इन्द्रियाग्निषु जुह्वति ॐ श्रीं ह्रीं क्लीं सहस्रारहुं स्वाहा सर्वाणीन्द्रियकर्माणि
प्राणकर्माणि चापरे आत्मसंयमयोगाग्नौ जुह्वति ज्ञानदीपिते ॐ श्रीं ह्रीं क्लीं सहस्रारहुं फट् स्वाहा द्रव्ययज्ञास्तपो यज्ञाः योगयज्ञास्तथा परे स्वाध्याय ज्ञानयज्ञाश्च यतयः संशितव्रताः ॐ श्रीं ह्रीं क्लीं सहस्रारहुं फट् स्वाहा अपाने जुह्वति प्राणम् प्राणे पानं तथा परे प्राणापानगतिरुद्ध्वा प्राणायामपरायणाः ॐ श्रीं ह्रीं क्लीं सहस्रारहुं फट् स्वाहा अपरे नियताहाराः प्राणान् प्राणेषु जुह्वति सर्वेऽप्येते यज्ञविदः यज्ञक्षपितकल्मषाः ॐ श्रीं ह्रीं क्लीं सहस्रारहुं फट् स्वाहा यज्ञशिष्टामृतभुजः यान्ति ब्रह्म सनातनम् नायं लोकोऽस्यय यज्ञस्य कुतोऽन्यः कुरु सत्तम ॐ श्रीं ह्रीं क्लीं सहस्रारहुं फट् स्वाहा एवं बहुविधा यज्ञाः वितता ब्रह्मणो मुखे कर्मजान् विद्धितान् सर्वान् एवं ज्ञात्वा विमोक्ष्यसे ॐ श्रीं ह्रीं क्लीं सहस्रारहुं फट् स्वाहा श्रेयान् द्रव्यमयाद् यज्ञात् ज्ञानयज्ञः परन्तप सर्वं कर्माखिलं पार्थ ज्ञाने परिसमाप्यते ॐ श्रीं ह्रीं क्लीं सहस्रारहुं फट् स्वाहा तद्विद्धि प्रणिपातेन परिप्रश्नेन सेवया उपदेक्ष्यन्ति ते ज्ञानम् ज्ञानिनस्तत्त्वदर्शिनः ॐ श्रीं ह्रीं क्लीं सहस्रारहुं फट् स्वाहा यज्ञात्वा न पुनर्मोहम् एवं यास्यसि पाण्डव येन भूतान्यशेषेण द्रक्ष्यस्यात्मन्यतो मयि ॐ श्रीं ह्रीं क्लीं सहस्रारहुं फट् स्वाहा अपि चेदसि पापेभ्यः सर्वेभ्यः पापकृत्तमः सर्वं ज्ञानप्लवेनैव वृजिनं सन्तरिष्यसि ॐ श्रीं ह्रीं क्लीं सहस्रारहुं फट् स्वाहा यतैतांसि समिद्धोऽग्निः भस्मसात् कुरुते अर्जुन ज्ञानाग्निः सर्वकर्माणि भस्मसात् कुरुते तदा ॐ श्रीं ह्रीं क्लीं सहस्रारहुं फट् स्वाहा न हि ज्ञानेन सदृशम् पवित्रमिह विद्यते तत्स्वयं योगसंसिद्धः कालेनात्मनि विन्दते ॐ श्रीं ह्रीं क्लीं सहस्रारहुं फट् स्वाहा श्रद्धावान् लभते ज्ञानम् तत्परसंयन्तेन्द्रियः ज्ञानं लब्ध्वा परां शान्तिम् अचिरेणाधिगच्छति ॐ श्रीं ह्रीं क्लीं सहस्रारहुं फट् स्वाहा अज्ञश्च श्रद्धधानश्च संशयात्मा विनश्यति नायं लोकोऽस्ति न परः न सुखं संशयात्मनः ॐ श्रीं ह्रीं क्लीं सहस्रारहुं फट् स्वाहा योगसन्न्यस्तकर्माणं ज्ञानसञ्चिन्न संशयम् आत्मवन्तं न कर्माणि निबध्नन्ति धनञ्जय ॐ श्रीं ह्रीं क्लीं सहस्रारहुं फट् स्वाहा तस्मादज्ञानसम्भूतं हृत्स्तं ज्ञानासीनात्मनः
चित्वैनं संशयं योगम् आतिष्ठोत्तिष्ठ भारत। ॐ ह्रीं ह्रीं क्लीं सहस्रारहुं भट् स्वाहा। ॐ तत्सत् इति श्रीमद्भगवद्गीतासु उपनिषत्सु ब्रह्मविद्यायां योगशास्त्रे श्रीकृष्णार्जुनसंवादे ज्ञानकर्मसन्न्यासयोगो नाम चतुर्थोऽध्यायः। ॐ श्री परमात्मने नमः। अथ पंचमोऽध्यायः। अर्जुन उवाच सन्न्यासं कर्मणां कृष्ण पुनर्योगं च संशसि यत्रेययेतयोरेकम् तन्मे ब्रूहि सुनिश्चितम्। ॐ ह्रीं ह्रीं क्लीं सहस्रारहुं भट् स्वाहा। श्रीकृष्णार्पणमस्तु। श्रीं कृष्णाय गोविन्दाय गोपीजनवल्लभाय वराय वरमुरुषाय परमात्मने पराय सर्वमन्त्रेन्द्रौघसहस्राणि ॐ नमो भगवते महासुदर्शनाय धीत्रे धारपरियाय सर्वदिक्षामनगाय ब्रह्मणे परञ्ज्योतिषे स्वाहा। ॐ ह्रीं ह्रीं क्लीं सहस्रारहुं भट् स्वाहा। अद्यपूर्वोक्ते ब्रह्मणविधेयेन प्रतिष्ठायां अस्यां वर्तमानायां शोभातीतौ स्थलशुद्ध्यर्थं भाण्डशुद्ध्यर्थं धर्मोपकरणसिद्ध्यर्थं सिद्ध्यर्थसिद्धिपुण्याहारनं जलयिष्ये। पाण्डधिक्रान्नाहारं निष्णारस्य वाजिनः सुरभिरामभागरत्वनायहं निरारिदते आभोविष्ठामजाभवस्तानुभोज्येतधातना महेरणाय दर्शने योगशिवधमानदत्तस्य भालजनेहनः उशतीरिव भालरः तात्मा अरङ्गमामभोयशब्दयारजन्मलः आभोजनयधाजनः हिरण्यपदधातयप्पामहाजालजालत्तस्य भोजासिन्द्रः अग्निञ्जालब्धं ददिले विलोभास्ताः आभुस्सज्जस्यो नाभवन्द यासाहं राजावदघायादिमध्ये सत्यारधे अवस्थ्यञ्जनानाम् मधुश्रुतस्य जयोजा प्राभगास्तानः आभुस्सज्जस्यो नाभवन्द यासाहं देवादिविगन्वन्ति भक्षं याऽन्तरिक्षे भवता भवन्ति याः पृथिवीं वयसवन्वन्ति शुक्रास्तानः आभुस्सज्जस्यो नाभवन्द शिवेन माशस्यता पश्यतामस्य वया धनवाभत्प्रदस्तसम्मे सर्वाहं मत्मेहो रक्षसतो भवे भामनिमध्यो बलमोझो निधत्ता पवमानः सुभर्जनः पवित्रेण विशर्षणिः यः पोदासपनादमा पुनन्दमादेव जनाः पुनन्दमनमाभिया पुनन्दविश्व आयवः जालमेधः पवित्रपदे पवित्रेण मुनाहिमा शुक्रेण देवदेव्यते आग्ने कृत्वा तदोहं वृणो तृप्ते पवित्रमस्यसि अग्ने विजतमन्द्रः ब्रह्मणेन मुनीमहे वाभ्यां देवसविनः पवित्रेण समेन च इदं ब्रह्म मुनीमहे वैश्वदेवीमुतने देव्याः यस्ते भक्ते स्तनभवीनपृष्ठाः तया वदन्तः सधमाद्येषु वयज्ञश्यामपदयोरहीनाम् वैश्वानरश्मिभिर्मामुनाद वादप्राणेने हिरोमयोभूः जनामदेव्येन मामुनीनाम् बृहद्भिः समिधस्त्रिभिः परिशिष्टेन देवमन्मभिः अग्ने लक्षैः पुनाहिमा येन देवा पुनता येनामो दिव्यं गतः येन दिव्येन ब्रह्मणा इदं ब्रह्म मुनीमहे यः पामहानेरध्येने ऋषिभिः सम्भृतहं रसम् सर्वः शभोदमश्नादि सदिदं वादविश्वना पामहानेर्योऽध्येने ऋषिभिः सम्भृतहं रसम् तस्मै सरस्वती दुहे क्षीरहं सत्यमधोदहम् पामहाने स्वस्तिजनीः सुदहाहिमयस्वतीः ऋषिभिः सम्भृतोदः ब्राह्मणे शुभदहं गिराम् पामहाने तिरन्दनः इमं प्राणमथ अमाम् कामान् समर्थयन्दनः देवैर्देवैः समाभृताः पामहाने स्वस्तिजनीः सुदहाहिमयस्वतः ऋषिभिः सम्भृतोदः ब्राह्मणे शुभदहं गिराम् येन देवा पवित्रेण आत्मानं पुनदे सदाः तेन सहस्रधारेण पावमान्यं पुनन्दमा
प्राजापत्यं पवित्रं शताध्यामदम्भिर्मयं तेन ब्रह्मविनामयं प्रोदं ब्रह्ममुनेमहे इन्द्रस्वरेणे सगमापुनाद श्रावः सत्यावरुणस्य बीज्याः यमो राजाः प्रभुनाभिपुनादमा जातवेदा भोज्यं ध्यापुनाद भूर्भुवः सुवः तच्छन्यो रावृणीमहे दानं यज्ञाय दानं यज्ञपदये ऋषिभिः स्वस्तिरस्तमः सत्यनुमानसेभ्यः वर्धन्यगादभेदशं षण्णाहस्तद्यवदेः शं चतुष्पदे ॐ शान्ति शान्ति शान्तिः ॐ वरुणाय नमः ॐ प्रदेशे नमः ॐ सरोविने नमः ॐ अवामपदने नमः ॐ मकरवाहनाय नमः ॐ तीर्थराजाय नमः ॐ जलाधिपतये नमः ॐ वरुणाय नमः ॐ वृत्ते नमः ॐ विरुद्धे नमः ॐ विद्याले नमः ॐ सर्वभूतगर्भुराले नमः ॐ श्रद्धाले नमः ॐ विभूक्षे नमः ॐ सुरभ्ये नमः ॐ परमात्महारे नमः ॐ माषे नमः ॐ पद्मालयाधे नमः ॐ पद्माले नमः ॐ शिशये नमः ॐ स्वाहाले नमः ॐ सुधाले नमः ॐ सुधाले नमः ॐ धन्याले नमः ॐ हिरण्मये नमः ॐ लक्ष्मी नमः ॐ नित्यपुष्टाले नमः ॐ विभावरिधे नमः ॐ आदित्ये नमः ॐ दित्ये नमः ॐ दीप्ताले नमः ॐ वसुधाले नमः ॐ वसुधारिण्ये नमः ॐ कमलाले नमः ॐ कान्ताले नमः ॐ कामाक्षी नमः ॐ क्रोधसम्भवाले नमः ॐ अनुग्रहप्रदाये नमः ॐ बुद्धये नमः ॐ अनघाले नमः ॐ हरिवल्लभाले नमः ॐ अशोकाले नमः ॐ अवधाले नमः ॐ दीप्ताले नमः ॐ लोकशोकविनाशिन्ये नमः ॐ धर्मनिलयाले नमः ॐ करुणाले नमः ॐ लोकमात्रे नमः ॐ ब्रह्मप्रियाले नमः ॐ पद्महस्ताले नमः ॐ पद्माक्षे नमः ॐ पद्मसुन्दरिगे नमः ॐ पद्मोद्भवाले नमः ॐ पद्ममुख्ये नमः ॐ पद्मनाभप्रियाले नमः ॐ वरमाले नमः ॐ पद्ममालाधराले नमः ॐ देव्यै नमः ॐ पद्मिन्ये नमः ॐ वज्रगन्धिन्ये नमः ॐ पुण्यगन्धाले नमः ॐ सुप्रसन्नाले नमः ॐ प्रसादाभिबुद्धे नमः ॐ प्रभाले नमः ॐ चन्द्रवदनाले नमः ॐ चन्द्राले नमः ॐ चन्द्रसहोदर्ये नमः ॐ चतुर्भुजाले नमः ॐ चन्द्ररूपाले नमः ॐ इन्दिराले नमः ॐ इन्द्रसेनलाले नमः ॐ आह्लादजनन्ये नमः ॐ शुष्ये नमः ॐ शिवाले नमः ॐ शिवहर्ये नमः ॐ सत्ये नमः ॐ विमलाले नमः ॐ विश्वजनन्ये नमः ॐ दुष्ट्ये नमः ॐ दारिद्र्यनाशिन्ये नमः ॐ वेदिपुष्करण्ये नमः ॐ शान्ताले नमः ॐ शुक्लमाल्याम्बराले नमः ॐ श्रिये नमः ॐ भास्करिये नमः ॐ बिल्वल्लयाले नमः ॐ वरारोहाले नमः ॐ यशस्विन्ये नमः ॐ वसुन्धराले नमः ॐ उदाराङ्गाले नमः ॐ हरिण्ये नमः ॐ देवमालिन्ये नमः ॐ भगदान्यहर्ये नमः ॐ सिद्धये नमः ॐ त्रैणसौम्याले नमः ॐ शुभप्रदाने नमः ॐ गुरुवेश्वरानन्दाले नमः ॐ नरलक्ष्मी नमः ॐ शतप्रदाने नमः ॐ शुभाले नमः ॐ हिरण्यप्राहाराले नमः ॐ समुद्रनिलयाले नमः ॐ जयाले नमः ॐ मङ्गलाले नमः ॐ देव्ये नमः ॐ विष्णुभक्तसहस्राले नमः ॐ विष्णुपत्न्ये नमः ॐ प्रसन्नाक्षे नमः ॐ नारायणसमाश्रिताले नमः ॐ दारिद्र्यध्वंसिन्ये नमः ॐ देव्ये नमः ॐ सर्वभद्रवारण्ये नमः ॐ नवदुर्गाले नमः ॐ महाकाल्ये नमः ॐ ब्रह्मविष्णुशिवात्मिकाले नमः ॐ त्रिकालज्ञानसम्पन्नाले नमः
ఓం భవనేశ్వర్యై నమః ఓం జ్ఞానద్విరస్తుతి సర్వవిజ్ఞే త్రిగుణాత్మికాయే శ్రీలలితామధురేశ్వర్యై నమః నానావిధ పరిమళ పత్రపుష్పాణి సమర్పయామి ఓం పూర్ణాహుతిమత్సమాన్యహోనే సర్వం మయి పూర్ణాహుతిః सर्वमेवाप्नोति अथोऽयं मयि पूर्णाहुतिः अस्यामेव प्रतिष्ठति तत्तदे अग्नेरविधः सप्तजिह्वाः सप्तहृदयसप्तधामप्रियाणि सप्तहोत्राः सप्तधात्वा यजन्ति सप्तयोनिः रावृणत्वा धृतेन स्वाहा अग्नये सप्तवदयिरं नमः सपरिवारयज्ञेश्वराय नमः सर्वाभ्यो देवताभ्यो नमः समस्तोपचारान् समर्पयामि